श्रीललितामूलमन्त्रकवचम् अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललितापराम्बा देवता ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिताकवचस्तवरत्नमन्त्रजपे विनियोगः। करन्यासः ऐं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ऐं हृदयाय नमः ह्रीं शिरसे स्वाहा श्रीं शिखायै वषट् श्रीं कवचाय हुं ह्रीं नेत्रत्रयाय वौषट् ऐं अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीषादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्ताञ्चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। लमित्यादिपञ्चपूजां कुर्यात् लं पृथ्वी तत्त्वात्मिकायै श्रीललितादेव्यै गन्धं समर्पयामि। अहम् आकाशतत्त्वात्मिकायै श्रीललितादेव्यै पुष्पं समर्पयामि। यं वायुतत्त्वात्मिकायै श्रीललितादेव्यै धूपं समर्पयामि। रं वह्नितत्त्वात्मिकायै श्रीललितादेव्यै दीपं समर्पयामि। वं अमृततत्त्वात्मिकायै श्रीललितादेव्यै अमृतनैवेद्यं समर्पयामि। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य अथ कवचम् ककारः पातु शीर्षं मे एकारः पातु बालकम् एकारश्चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञितः हकारः पातु कण्ठं मे सकारः स्कन्धदेशकम् ककारो हृदयं पातु हकारो जठरं तथा लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकम् कामकूटः सदा पातु कटिदेशं ममावतु सकारः पातु चोरू मे ककारः पातु जानुनी लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फकौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहन्निरतः प्रातस्तस्य लोकावशं वदाः। उत्तरन्यासः ऐं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ऐं हृदयाय नमः ह्रीं शिरसे स्वाहा
श्रीं शिखायै वषट् श्रीं कवचायहं ह्रीं नेत्रत्रयाय वौषट् ऐं अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्विमोकः इति श्रीललितामूलमन्त्रकवचम्।